अभिवादये अहमस्मि गवीषद्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। राष्ट्रमण्डलाध्यक्षाणां पीठासीनाधिकारिणां च 28तमं सम्मेलनमद्य प्रभृति नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी कुर्यात् सम्मेलनस्य उद्घाटनं। संसदीयव्यवस्थायाः सुदृढतायै भवेत् महत्त्वपूर्णा चर्चा। प्रवर्तननिदेशालयस्य ममता बनर्जी इत्यस्य च प्रकरणे शीर्षन्यायालये अद्य भवेत् वादश्रवणम्। प्रवर्तननिदेशालयेन कोलकातानगरे आईपैक इत्येतस्य समवायस्य सहसान्वीक्षणक्रमे अवरोधोत्पादनपरः आरोपः अस्ति ख्यापितः। महाराष्ट्रराज्ये बीएमसी इत्येतत् समेत्य सर्वेभ्यः 29 नगरनिकायेभ्यः नैर्वाचनिकं मतदानमद्य। महायुति महाविकास अघाड़ी इत्येतयोः जायेत प्रभुत्वपरीक्षा। देशः अद्य आचरति भारतीयसेना दिवसम्। सीमासु देशरक्षार्थं प्रतिपलं संलग्नानां वीरसैनिकानां साहसबलिदानसमर्पणादीनां स्मरणस्य दिवसः एषः। सम्प्रति वार्ताः विस्तृतीकृताः। नवदिल्ल्याम् अद्य प्रभृति राष्ट्रमण्डलाध्यक्षाणाम् अथ पीठासीनाधिकारिणां 28तमं CSPOC इत्येतत् सम्मेलनं समारभते। तावत् प्रधानमन्त्री नरेन्द्र मोदी संविधानसदनस्य ऐतिहासिके केन्द्रीयकक्षे एतस्य सम्मेलनस्य उद्घाटनं कुर्यात्। त्रिदिवसात्मके अस्मिन् सम्मेलने 60संख्याकानां राष्ट्रमण्डलदेशानाम् अथ अर्धस्वायत्तसंसदाम् अध्यक्षाः अथ पीठासीनाधिकारिणः भागं गृह्णन्ति। सम्मेलनस्य प्रथमे दिवसे अद्य स्थायीसमित्याः उपवेशनं भवेत्। लोकसभाध्यक्षः ओम बिडला इत्यसौ अस्याः स्थायीसमित्याः अध्यक्षतां कुर्यात् इति। पोंगल पर्वणि उत्साहः समग्रे अपि देशे दृष्टिङ्गतः। दिल्ल्यां प्रधानमन्त्री मोदी अपि एतस्मिन् पोंगल पर्वणि सम्मिलितः अभवत्। केन्द्रीय सूचना प्रसारण राज्यमन्त्रिणः डॉ एल मुरुगन इत्यस्य दिल्लीस्थिते आवासे जाते आयोजने प्रधानमन्त्री यथाविधानं पूजानुष्ठानादिकं विहितवान्। एतस्मिन् अवसरे प्रधानमन्त्री उक्तवान् यत् पोंगल इत्येतत् अधुना वैश्विकपर्वत्वेन ख्यातं गतम् अस्ति। अथ च तमिलसंस्कृतिः देशाय एव न अपितु समग्र विश्वाय रिक्थभूता अस्ति। असौ एतदवसरे पोंगल इत्येतत् प्रकृतिं प्रति प्रेम्णः प्रतीकभूतं पर्व संसूचितवान्। अथ तमिलसंस्कृतेः माहात्म्यं वैशिष्ट्यानि च अत्रावसरे असौ विज्ञापितवान्। प्रधानमन्त्री नरेन्द्र मोदी पोंगल इत्येतत् प्रकृतिप्रेमपरं पर्वत्वेन संसूचितवान्। वस्तुतः प्रधानमन्त्रिणः सन्देशमाकर्ण्य कृषकाः प्रेरिताः जाताः। एतस्मिन् च अवसरे विभिन्नराज्यानां कृषकाः स्वीयान् अभिप्रायान् प्रकाशितवन्तः। बिहारराज्यीयाः किं वा मध्यप्रदेशवास्तव्याः कृषकाः एतस्मिन् क्रमे अग्रत्वं भजन्ते। बिहारराज्यीयाः कृषकाः कथितवन्तः यत् जलप्रबन्धने अथ रासायनिकोर्वरकेषु निर्भरतां न्यूनां कर्तुं संकल्पिताः उपायाः लाभकराः स्युः इति। प्राकृतिक खेती बहुत अच्छा चीज़ है और इससे वाटर रिसोर्सेज का ड्रिप इरिगेशन से बहुत बड़ा फर्क पड़ता है। इससे पानी की बचत होती है, फसल बहुत अच्छा होता है, भरपूर होता है। आज के टाइम में प्राकृतिक खेती बहुत ही अच्छी चीज़ होती है। साथ साथ ड्रिप इरिगेशन भी बहुत अच्छी चीज़ है, जिससे कि वाटर मैनेजमेंट भी अच्छा होता है, फसल भी अच्छी होती है और पानी की बचत भी होती है। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः मकरसंक्रान्तिपर्वणः शुभावसरे गोरखनाथमन्दिरे पूजां विहितवान्। एतस्मिन् अवसरे मन्दिरे गुरुगोरखनाथं प्रति कृशरम् अर्पयितुम् आगतेभ्यः श्रद्धालुभ्यः प्रदेशवासिभ्यः च मकरसंक्रान्तिपर्वणः शुभकामनाः असौ प्रदत्तवान्। मकर संक्रांति भारत के पर्व और त्योहारों की परंपरा का एक अत्यंत महत्वपूर्ण पर्व है। पर्व एक ऐसा पर्व है जो देश के अंदर नाम और रूप अलग अलग होंगे लेकिन आयोजित होता है। आज गोरखपुर में भगवान गोरक्षनाथ जी के प्रति आस्था व्यक्त करने के लिए लाखों की संख्या में श्रद्धालुजन पंक्ति में लग करके अपना इंतजार कर रहे हैं।
मैं इस अवसर पर सभी श्रद्धालुजनों का हृदय से स्वागत करता हूं। प्रदेशवासियों को का अभिनंदन करते हुए मकर संक्रांति की अपनी मंगलमय शुभकामनाएं उन सबके प्रति व्यक्त करता हूं। कोलकाता नगरे आईपैक इत्येतेन सम्बद्धे सहसान्वीक्षणक्रमे ममता बनर्जी इत्येतया कृतायाः बाधायाः अनन्तरम् अद्य ममता बनर्जी इत्येतां विरुध्य शीर्षन्यायालये वादश्रवणं भवेत्। एषा हि याचिका प्रवर्तननिदेशालयेन प्रवर्तिता अस्ति। एतस्यां याचिकायां प्रवर्तननिदेशालयः मुख्यमन्त्रिपदासीनायां ममता बनर्जी इत्येतस्याम् अथ शीर्षेषु आरक्ष्याधिकारिषु गम्भीरान् आरोपान् ख्यापितवान्। अवधातव्यमस्ति यत् प्रवर्तननिदेशालयस्य सहसान्वीक्षणे ममता बनर्जी इत्येतस्याः अधिकारिणः प्रमाणानि नष्टानि कृतवन्तः अथ मिथ्यावचनानि उपस्थाप्य प्रत्यादेशान् प्रदत्तवन्तः आसन् इति। पश्चिमबङ्गालराज्यस्य मुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्येतस्याः इतोपि एकं जनोद्वेगकरं वक्तव्यं समक्षम् आगतं। कथ्यमानमस्ति यत् ममता बनर्जी इत्येतस्याः कथनमेतत् फरक्का-सदृशानां घटनानां कारणभूतमस्ति। ममता बनर्जी इत्यसौ स्वीये कथने आवाहनं करोति यत् जनाः SIR इत्यनेन सम्बद्धानाम् अधिकारिणः यावत् गत्वा स्वीयाधिकारं बलपूर्वकं स्वीकुर्युः इति। आईपैक इत्येतस्यां समित्यां प्रवर्तननिदेशालयस्य कार्याचरणसम्बद्धे प्रकरणे कलकत्तोच्चन्यायालयेन तृणमूल कांग्रेस इत्येतस्य दलस्य दृढख्यापनपरम् अभ्यर्थनं निरस्तीकृतम्। एतस्य अनन्तरं भाजपा इत्येतस्य दलस्य सांसदः सुधांशुः त्रिवेदी ममता बनर्जी इत्येताम् अभिलक्ष्य वाक्प्रहारं कृतवान्। असौ कथितवान् यत् ममता बनर्जी इत्येषा स्वीये आरक्षिबले अथ कर्मचारिषु न विश्वसिति। अयं हि तृणमूल कांग्रेस इत्येतस्मिन् दले जनतायाः विश्वासस्य समाप्तिपरः संकेतः अस्ति इति। पश्चिम बंगाल में उच्च न्यायालय ने आज तृणमूल कांग्रेस के दावे को जिस प्रकार से निरस्त कर दिया है, उससे संवैधानिक दृष्टि से यह बात स्पष्ट हो गई है कि तृणमूल कांग्रेस का दावा नैतिक और संवैधानिक दृष्टि से सर्वथा अनुचित था। परंतु यह प्रक्रिया कई राजनीतिक सवाल भी उठाती है कि ममता जी कृपया ये बताइए, ये भारत के इतिहास में ऐसा पहला मौका है जब किसी निजी संस्थान के बचाव के लिए कोई राजनीतिक दल उतरा हो। यदि उसके बाद भी उनको ये लगा कि उस संस्थान में उनके पास कोई संवेदनशील जानकारी थी, तो ममता जी ने अपनी पुलिस पर भी भरोसा नहीं किया। अर्थात पश्चिम बंगाल की सरकार यह मानती है कि उनका खुद की पुलिस भरोसे के लायक नहीं है, इसलिए ममता जी स्वयं जाकर वहां पर उपस्थित हुई। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य श्वः च पञ्जाब राजस्थान राज्ययोः यात्रां कुर्यात्। तावत् राष्ट्रपतिवर्या अद्य अमृतसरस्थले गुरुनानकदेवविश्वविद्यालयस्य 50तमे वार्षिके दीक्षान्तसमारोहे सम्मिलिता भवेत्। तदनु राष्ट्रपतिवर्या श्वः जालन्धरनगरे डॉ BR अम्बेडकर राष्ट्रियप्रौद्योगिकीसंस्थानस्य 21तमे दीक्षान्तसमारोहे अपि उपस्थिता भवेत्। तस्मिन्नेव दिने असौ जयपुरे अष्टोत्तरैकसहस्रकुण्डपरे हनुमन्महायज्ञसम्बद्धे अनुष्ठाने अपि समुपस्थिता भवेत्। देशः अद्य भारतीयसेनादिवसम् आचरति। अद्यतनं दिनं तेभ्यः वीरेभ्यः समर्पितमस्ति ये साहसबलिदानसमर्पणादिभिः देशसेवां कुर्वन्ति। सीमासु अहोरात्रं रक्षायाम् उपस्थिताः एते वीरभटाः विशिष्टाः सन्ति। ऐषमः सेनादिवसः राजस्थानराज्यस्य राजधान्यां जयपुरनगरे आयोज्यमानं भवेत्। दिल्ल्यां नीत्यायोगेन 24,200तमवर्षीयम् एक्सपोर्ट प्रिपेरेडनेस इंडेक्स इत्येतत् सम्बद्धं प्रतिवेदनं प्रख्यापितम्। एतत् हि प्रतिवेदनं नीत्यायोगस्य मुख्य कार्यपालकाधिकारी BVR सुब्रह्मण्यम् इत्येषः उद्घाटितवान्। एतस्मिन् क्रमे सुब्रह्मण्यं वर्यः प्रतिपादितवान् यत् देशस्य आर्थिकप्रगत्यां निर्यातस्य भूमिका उल्लेखनीया अस्ति। असौ अग्रे अवदत् यत् देशस्य अर्थव्यवस्थायाः 4 प्रमुखाः स्तम्भाः सन्ति। ते सन्ति उपभोगः, प्रशासकीयनिवेशः, निजनिवेशः अथ निर्यातः च। एतेन सममेव असौ अकथयत् यत् भारतीयायाम् अर्थव्यवस्थायां भूयोऽपि प्रतिशतं 20% योगदानं निर्यातस्य अस्ति। एतदर्थं देशस्य विकासार्थं निर्यातः अत्यावश्यकः अस्ति इति।
एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।